श्री हयग्रीव कवचम। पार्वत्युवाच देवदेव महादेव करुणाकर शंकर त्वया प्रसादशीलेन कथितानि रमापतेः बहूनामवताराणां बहुनि कवचानि च इदानीं श्रोतुमिच्छामि हयास्य कवचं विभो। शिव उवाच देवि प्रियं वदेतुभ्यं रहस्यमपि मत्प्रिये कलशाम्बुधिपीयूषं हयास्य कवचं वदे। महाकल्पान्तयामिन्यां सञ्चरंस्तु हरिस्वयं लीलया हयवक्त्राख्य रूपमास्थाय यो हरत्। पुत्रवात्सल्यतो मह्यं विरिञ्चिरुपदिष्टवान् हयास्य कवचस्यास्य ऋषिर्ब्रह्मा प्रकीर्तितः। छन्दोऽनुष्टुप तथा देवो हयग्रीव उदाहृतः ह्रौं बीजं तु समाख्यातं ह्रीं शक्तिः समुदाहृता। ॐ कीलकं समाख्यातमुच्चैरुत्कीलकं तथा लक्ष्मीकराम्भोरुह हेमकुम्भ पीयूषपूरैरभिषिक्तशीर्षम् व्याख्याक्षमालाम्बुजपुस्तकानि हस्तैर्वहन्ति हयतुण्डमीडे। सुधासिक्तः शिरः पातु फालं पातु शशिप्रभः दृशौ रक्षतु दैत्यारिः नासां वाजृम्भवारिधिः। श्रोत्रं पातु स्थिरश्रोत्रः कपोलौ करुणानिधिः। मुखं पातु गिरां स्वामी जिह्वां पातु सुरारिहृत्। हनूं हनुमतः सेव्यः कण्ठं वैकुण्ठनायकः। ग्रीवां पातु हयग्रीवः हृदयं कमलाकरः। उदरं विश्वभृत् पातु नाभिं पङ्कजलोचनः। मेढ्रं प्रजापतिः पातु ऊरू पातु गदाधरः। जानुनी विश्वभृत् पातु जङ्घे च जगतां पतिः। गुल्फौ पातु हयध्वंसी पादौ विज्ञानवारिधिः। प्राच्यां रक्षतु वागीशः दक्षिणस्यां वरायुधः। प्रतीच्यां विश्वभृत् पातु उदीच्यां शिववन्दितः। ऊर्ध्वं पातु हरिः साक्षात् अधः पातु गुणाकरः। अन्तरिक्षे हरिः पातु विश्वतः पातु विश्वसृट्। य एतत्कवचं धीमान् सन्नह्येन्निजविग्रहे दुर्वादिराक्षसव्यूहैः स कदाचिन्न बाध्यते। पठेत् य एतत्कवचं त्रिसन्ध्यं भक्तिभावितः मूढोऽपि गीष्पतिस्पर्धी जायतेनात्र संशयः।